संस्कृतेन पाठनं गीतचिन्तनं। संस्कृतेन पाठनं संस्कृताय जीवनं, संस्कृतेन पाठनं संस्कृताय अर्पणम्। पाठनं व्यक्तायां वाचि पठः धातोः णिच् प्रत्ययरूपपाठि धातोः ल्युट् प्रत्ययान्तरूपम्। अन्ये पठन्तु इति बोधनं प्रेरणा वा। साधकतमं करणम् अष्टाध्यायी प्रथम अध्यायः चतुर्थपादः 42तमं सूत्रम्। क्रियासिद्धौ प्रकृष्टोपकारकं कारकं करणसंज्ञं स्यात् इति आचार्यः महाबलेश्वरभट्टः कारकपुस्तके वर्णयति। पाठनाय शिक्षकस्य आवश्यकता भवति। बोध्यवस्तु किञ्चन, बोधनीयः छात्रः च कश्चन। पुस्तकानि पाठ्योपकरणानि उदाहरणानि इति बहुभिः उपायैः अध्यापकः पाठयेत्। परन्तु संस्कृतं साधकतमं भवेत् इत्यस्मात् संस्कृतेन पाठनम् इति प्रयोगः कृतः। तादर्थ्ये चतुर्थी वाच्या इति वार्तिकम्। तादर्थ्ये उपकार्योपकारकभावसम्बन्धे विवक्षिते उपकार्यात् चतुर्थी भवति इति पुनः वर्णयति कारकपुस्तकलेखकः। जीवनम् उपकारकं, संस्कृतम् उपकार्यम्, उपकार्यात् चतुर्थी इत्यतः संस्कृताय जीवनम्। यदि कश्चन संस्कृतेन पाठनं करोति तर्हि सः साक्षात् संस्कृताय जीवति। सः अन्यानि कार्याणि कुर्यात्, परन्तु तत्सर्वं संस्कृतेन पाठनम् उपकरोति। अतः संस्कृतेन पाठनं संस्कृताय जीवनम् इत्यनेन समानं भवति। तथैव संस्कृतेन पाठनं संस्कृताय अस्माभिः कृतं समर्पणम् अपि भवति। एकैकपदमपि निक्षिपाम तत्पथे, प्रत्यूहकण्टकम् उत्खनाम तत्पथे, लक्ष्यमुन्नतं तदा प्राप्नुयाम तत्पथे। तादृशं यत्र संस्कृतं साधनतमं कृत्वा पाठ्यते तत्र संस्कृतेन पाठनम् एव पन्थाः। एकं च एकञ्च एकैकम् इत्युक्ते प्रत्येकम्। अस्माकं प्रत्येकं पादक्षेपः तस्मिन् पथि भवेत्, परन्तु तत्पथे कण्टकाः सन्ति। ऋक्पूरब्धूः पथामानक्षे अष्टाध्यायी पञ्चम अध्यायः चतुर्थपादः 74तमं सूत्रम्। इत्यनेन सूत्रेण पथिन् इति शब्दे उत्तरपदे सति समासान्तस्य अप्रत्ययस्य विधानात् तत्पथशब्दः अकारान्तः निष्पद्यते। तस्मात् सप्तम्यन्तं तत्पथे इति रूपं सम्भवति। अशास्त्रीयं पाठनम् असंस्कृतेन पाठनम् इत्याद्याचरणं कण्टकशब्देन विवक्षितम् इति ऊहे। वायुकृतः अनर्थः इति कश्चन दृष्टान्तः श्रीवासुदेवब्रह्मेन्द्रसरस्वतीविरचिते विचारसागरग्रन्थे दत्तः अस्ति, यस्य अन्वयम् अस्मिन् प्रसङ्गे पश्यामि। यथा वायुः कण्टकीवृक्षेभ्यः कण्टकान् सर्वत्र प्रसारयति,
सरोवरेभ्यः कोमलानि कमलानि उन्नीय कण्टकेषु क्षिपति च, तथा असाधुशिक्षकाः असमीचीनपाठनेन कोमलशिष्याणां हानिं जनयन्ति। तदनु साधुशिक्षकेण तान् कण्टकान् उद्धृत्य यथा छात्राः पुनः न बाध्याः भवेयुः तथा अग्रे पाठनीयं भवेत्। प्रत्यूहः इत्युक्ते विघ्नः, सः एव कण्टकः अत्र। संस्कृतपाठनसत्पथे वर्तमानं प्रत्यूहकण्टकम् उत्खनाम, ततः दूरीकरवाम च इति तु अनुक्तम्। अतः संस्कृतेन पाठनस्य उत्तमं लक्ष्यं भवति इदानीन्तनछात्राः भविष्यति शिक्षकाः सम्भूय तदेव वर्त्म अनुसरन्तु इति। प्रत्यूहकण्टकस्य उत्खननेन अपक्षेपणेन च एतस्मिन् पथि वयं शिक्षकाः छात्राः च सिद्धिं प्राप्नुमः। चिन्तितं व्रतमिदम् आचराम जीवने, स्वीकृतं व्रतमिदं न त्यजाम जीवने, परजनैरपि व्रतं कारयाम जीवने। संस्कृतेन पाठनम् इति चिन्तनम् अस्माकं मनः प्राविशत्। एतद्व्रतम् इति स्वीकृत्य जीवने सदा आचराम, कदापि न त्यजाम। अस्माकम् आचरणेन अन्यान् अपि संस्कृतेन पाठनाय तथा प्रेरयाम, यथा ते अपि व्रतं स्वीकरिष्यन्ति। संस्कृतेन चिन्तनं मानसोल्लासनं, संस्कृतेन लेखनं सर्वकार्यसाधनं, संस्कृतेन भाषणं भरतवर्षभूषणम्। यथा संसिद्धाः पर्यटनाय वनप्रदेशं प्रविश्य सानन्दम् उल्लसन्ति, तथा संस्कृतेन चिन्तनम् अस्मासु संसिद्धिं जनयति। संस्कृतेन चिन्तनं श्रुतिषु स्मृतिषु शास्त्रेषु काव्येषु च सानन्दम् उल्लसनाय अस्मान् उपकरोति। एवम् उपकृताः संस्कृतज्ञाः यदा संस्कृतेन लिखन्ति तदा तेषां लेखाः भाविनः पथिकान् सहकुर्वन्ति। व्यासभगवतः ब्रह्मसूत्ररचनायाः विषये एवं प्रसिद्धिः वर्तते। वर्तमानान् शिष्यान् साक्षात् पाठयितुं शक्नोमि, परन्तु आगामिनि काले प्रत्यूहकण्टकेभ्यः शिष्याणां रक्षणाय कः उपायः इति सः चिन्तयामास। ततः तेन ब्रह्मसूत्राणि रचितानि। कियान् उत्तमः उपायः सः! कियतां जिज्ञासूनाम् उपकारी वर्तते ब्रह्मसूत्रसङ्ग्रहः। संस्कृतेन चिन्तनं संस्कृतेन लेखनाय साधकतमं भवति। मनसः उत्पततां वाक्यानां परिष्करणं प्रायेण लेखनव्यापारे एव सम्भवति। ईदृशेन अभ्यासेन आशुभाषणम् अपि दोषरहितं भवेत्। तथा संस्कृतेन चिन्तनं संस्कृतेन लेखनं च संस्कृतेन भाषणाय उत्कृष्टे साधने भवतः। भारतस्य सम्पत् तत्त्वचिन्तनम् एव। भारतस्य सम्पदः प्रकटनं संस्कृतेन यदि कृतं भवति तर्हि यशसे भवति। अतः संस्कृतेन भाषणं सम्पूर्णभरतवर्षस्य एव भूषणं भवति। तत्र यदि सर्वे भारतीयाः संस्कृतेन भाषमाणाः भारतस्य सम्पदः प्रकटनं कुर्वन्ति तर्हि भारतस्य ऐश्वर्यं वर्धते तराम्। तथैव यदि सर्वे
परस्परम् अपि संस्कृतेन सम्भाषणं कुर्वन्ति तर्हि भारतस्य सम्पत् अद्वितीया, अनुपमा, अनन्या च भवति। अतः वयं सर्वे संस्कृतेन पाठयाम। संस्कृतेन पाठनं संस्कृताय जीवनं गीतस्य रचयिता आचार्यः महाबलेश्वरभट्टः। प्रत्येकं धातुः फलं तदनुकूलं व्यापारं च बोधयति। लेखनक्रियायाः फलं लेखः, तदनुकूलव्यापाराः चिन्तनं, विषयसङ्ग्रहणं, वाक्यरचना, परिशीलनं, परिष्करणं, पुनर्लेखनम् इत्यादयः। संस्कृतेन पाठनं संस्कृताय जीवनं, संस्कृतेन पाठनं संस्कृताय अर्पणम्। एकैकपदमपि निक्षिपाम तत्पथे, प्रत्यूहकण्टकम् उत्खनाम तत्पथे, लक्ष्यमुन्नतं तदा प्राप्नुयाम तत्पथे। संस्कृतेन पाठनं संस्कृताय जीवनं, संस्कृतेन पाठनं संस्कृताय अर्पणम्। चिन्तितं व्रतमिदम् आचराम जीवने, स्वीकृतं व्रतमिदं न त्यजाम जीवने, परजनैरपि व्रतं कारयाम जीवने। संस्कृतेन पाठनं संस्कृताय जीवनं, संस्कृतेन पाठनं संस्कृताय अर्पणम्। संस्कृतेन चिन्तनं मानसोल्लासनं, संस्कृतेन लेखनं सर्वकार्यसाधनं, संस्कृतेन भाषणं भरतवर्षभूषणं। संस्कृतेन पाठनं संस्कृताय जीवनं, संस्कृतेन पाठनं संस्कृताय अर्पणम्। संस्कृताय अर्पणम्, संस्कृताय अर्पणम्।